अध्यायः अधुना वयं सर्वे अष्टमी कक्षार्थं उपनपुंसकलिंग शब्दानि पश्यामः। अत्र किम् के कानि इति प्रश्नानि आगच्छति चेत् उत्तरं किम् अस्ति इति पश्यामः। एतत् किम्, एकः प्रश्नं पृच्छति एकः बालकः, एतत् किम् अस्ति, तस्य उत्तरं किम् अस्ति, एकमेव अस्ति चेत् एतत् विमानम्, द्वे अस्ति चेत् एते विमाने, बहु अस्ति चेत् एतानि विमानानि, तानि भवतां समीपे अस्ति चेत् एतत् एते एतानि, परन्तु दूरे अस्ति चेत् किं वदन्ति, हा उच्चारणं किं कुर्मः, दूरे अस्ति चेत् तत् विमानं, ते विमाने, तानि विमानानि। अन्येकम् उदाहरणं पश्यामः, व्यजनं, ग्रीष्म ऋते व्यजनम् अस्ति, व्यजनं सर्वे जानन्ति व्यजनं किम् अस्ति, हा व्यजनं, व्यजने, व्यजनानि, एकमेव व्यजनम् अस्ति चेत् व्यजनम्, द्वे अस्ति चेत् व्यजने, बहु अस्ति चेत् व्यजनानि। अत्र पश्यन्तु व्यजनस्य चित्रं, तदनन्तरं छत्रस्य चित्रं पश्यतु, छत्रं, वर्षाकाले छत्रस्य उपयोगः भवति, हा छत्रम्, एतत् किम् अस्ति, एतत् छत्रम् अस्ति, एते के स्तः, एते छत्रे स्तः, एतानि कानि, एतानि छत्राणि। अन्येकम् उदाहरणं सिंहासनं, राजा कः उपविशति तत्र सिंहासने, राजा एव उपविशति, सिंहासनम्, एतत् किम् अस्ति, एतत् सिंहासनम् अस्ति, समीपे अस्ति चेत्, हा भवतः समीपे द्वे सिंहासना सन्ति, तदन्तं किम् उत्तरम्, एते के, एते सिंहासने, बहु सिंहासनानि अस्ति चेत् एतानि सिंहासनानि। अधुना अन्येकम् उदाहरणं पश्यामः वा, पश्यतु पात्रं, भवतां माता स्वयं पाकं करोति, तत् पात्रम्, एतत् पात्रम्, पात्रम्, एतत् किम् अस्ति, पात्रम् अस्ति, एते के, एते पात्रे स्तः, एतानि कानि, बहूनि अस्ति चेत् एतानि पात्राणि। अत्र अहम् एकम् उदाहरणं ददामि, पत्रं पात्रं, पत्रम् अर्थं कागदपत्रम्, पत्रम्, अत्र पश्यन्तु पत्र, पत्र कागदपत्र, परन्तु पात्रं, पात्रम् अस्त्र, भवतः माता पाकं करोति तत् पात्रम्। अन्येकम् उदाहरणं नाणकं, पश्यन्तु अहम् अत्र क्रीतवती नाणकम्, एकं नाणकं, द्वे नाणके, बहूनि नाणकानि, नाणकानि सर्वे जानन्ति अर्थं, हा नेत्रं, नेत्रम्, एतत् किम्, एतत् नेत्रम्, एते के, एते नेत्रे, एतानि कानि, नेत्राणि। अत्र पश्यन्तु मम समीपे द्वे नेत्रे स्तः, द्वे नेत्रे, द्वे कर्णे, एका नासिका, अत्र पश्यतु नेत्रे द्वे अस्ति तदर्थं नेत्रे। शङ्करः, शङ्करः कति नेत्राणि सन्ति वदन्तु, त्रीणि, उच्चारणं त्रीणि नेत्राणि सन्ति। अधुना वयं नूतनानि शब्दानि पश्यामः, एतत् किम् अस्ति, एतत् कमलम् अस्ति, एते के, प्रश्नार्थकप्रश्नमस्ति, द्वे अस्ति चेत् एते कमले, बहूनि कमलानि, नदी, नदी, नदी अस्ति चेत् वयं किं वदामः, नद्यां बहूनि कमलानि अस्ति चेत्, एतानि कानि, एतानि
कमलानि बहु कमलानि अस्ति चेत् तदनन्तरं पनसं जानन्ति वा पनसं जैक फ्रूट पनसं अर्थं किम् अस्ति जैक फ्रूट अत्र पश्यन्तु पनसं एतत् किम् एतत् पनसं पनसे पनसानि अत्र पश्यन्तु भवन्तः तर्कं करोतु एतत् किम् अस्ति इति प्रयत्नं कुर्वन्तु वदन्तु किम् अस्ति करोति वा किम् अस्ति आलुकम् आलुकम् अर्थं किम् अस्ति वदतु यस् करेक्ट् पोटेटो एतत् किम् एतत् आलुकम् एते के भवन्तः उत्तरं लिखन्तु अहं न वदामि एतानि आलुकानि अतः अत्र अस्ति नेत्रम् एतत् किम् अस्ति इति पश्यतु एतत् नेत्रम् अस्ति परन्तु यदा यदा भवतां सर्वे पठन्ति तदा तदा सम्यक् दृष्टि स्थापयित्वा कृते एतस्य उपयोगं करोति पश्यन्तु एतत् किम् अस्ति इति उपनेत्राणि बहूनि उपनेत्राणि अस्ति चेत् उपनेत्राणि वयं वदामः तदनन्तरं द्वे अस्ति चेत् किं वदामः भवन्तः पश्यतु तदनन्तरम् एकम् अस्ति चेत् किम् अस्ति इति भवतः एव लिखतु अहं न वदामि अधुना एतत् किम् अस्ति एतत् यस् करेक्ट् उत्तमं पुस्तकम् अस्ति हा उत्तरं लिखतु भवन्तः सर्वे अहं न वदामि अहं प्रश्नार्थकचिह्नमेव ददामि तदनन्तरम् एतत् एकं फलम् अस्ति हा तस्य फलस्य अत्र अपि लिखतु फलं फले तदनन्तरं किम् उत्तरम् आगच्छति भवतः एव लिखतु लशुनम् लशुनम् अर्थं किम् अस्ति हा भवतां माता स्वयंपाक कृते स्वयं पाकं कृते भवतः माता उपयोगं करोति लशुनम् लशुनम् एतत् उत्तरं किम् आगच्छति इति भवताम् एव पश्यतु तदनन्तरं वदतु लशुनं किम् आगतम् उत्तरमागच्छति श्वः अभ्यासक्रमे अहं पाठयामि अधुना वयं सर्वे एकं लघुं परीक्षां कुर्मः अत्र पश्यन्तु लघुपरीक्षा अस्ति हा भवन्तः सर्वे श्वः पाठं पठतु अनेकं लघुपरीक्षाम् अपि अस्ति अधुना एकं लघुपरीक्षां पश्यतु किं कानि किम् एकं कानि बहूनि न द्वे बहूनि किम् एकं कानि बहूनि किम् एतत् किं गृहं भवन्तः सर्वे एतत् उत्तरं लिखतु वस्त्रम् अस्य उत्तरं लिखतु एतत् किम् आगच्छति पर्णानि अहम् एतस्य उत्तरं लिखितवती भवतः एतत् उत्तरं लिखतु तदनन्तरं चतुर्थक्रमाङ्कं लशुनानि एतत् किम् आगच्छति भवतः लिखतु पत्रम् एतत् भवतः एव लिखतु मन्दिरम् एतत् लिखन्तु तदनन्तरम् अत्र आगच्छतु द्वारम् एतत् भवन्तः एव लिखतु कागदं भवन्तः एव लिखतु किम् उत्तरम् आगच्छति इति बस् यानम् अहमेव वदामि अत्र किम् आगच्छति लिखन्तु अहम् उक्तवन्तः तदनन्तरम् उक्तवती अस्ति तदनन्तरम् अत्र पश्यतु आलुकम् आलुकानि एतानि सर्वान् लिखन्तु तदनन्तरं प्रेषयन्तु